लोकक्षेमार्थं ग्रामक्षेमार्थं सकलजीवराशिष अष्टैश्वर्यविभागराक्षसत्यर्थम् आत्मानायं च पादारं च कमलालं द्योः कमलार्चनं दकृषेन्मावो हरि ओं हिरण्यवर्णामलिनीं स्वर्णप्रदां चन्द्रामरन्महीं लक्ष्मीं चातवेदोमापा रामहावजातवेदो लक्ष्मीं मनोकामनीं विश्यामृणं कामशम्भुतं पुरुषाणः अश्वभूपावनमुख्याः मुक्तिनागप्रमोदिनी श्रियं देवे वक्मे श्रीमादेवी चिददाः कांशोष्मन्यरण्यप्राहार आत्रां ज्वलन्तीं युक्तां दर्पयन्तीं वक्मे स्तां वन्दां भव्ये श्रियं चन्द्रां प्रभासां नक्षसां ज्वलन्तीं रुक्मिणीं चरणमहं प्रवत्य लक्ष्मीन शिलां तव मुनेः आदित्यवर्णे तपसोदिदासो वनस्पतिर्वादशोलादशान्मायान्तराख्या वाक्या लक्ष्मीः वैदमाहां देवशक्तिर्मुनिना सह प्राग्भक्तिं ददाद्मेः श्रुत्वा कामनां चेष्टां लक्ष्मीं मास्यां बोधं च सर्वं विस्मय कृतात् गन्धद्वारां दुरादशान् तपष्टाङ्गरीक्षणीः ईश्वरीगं सर्वभूतानां स्वामियोत्सये श्रियं मनसः कामागुदिं वासः सत्यमहीमहे वशुनां गोपन्यश्रेदां यशः कर्तमेन प्रजावृदामयि सम्भकर्तमा श्रियं वासमे कुले मातरं पुष्पमालिनी आवास्ते वशमे गृहे निषदेवी मातरं श्रियं वासमे कुले अत्रां पुष्करिणीं विष्णुं मङ्गलां पद्ममालीं चन्द्रां मृण्महीं लक्ष्मीं चातवेदोमप तामहजातवेदो लक्ष्मीं मनोकामीं विश्यां प्रबोधं दास्योस्वानन्देयं पुरुषाणहं पद्मप्रिये पद्मिनि पद्मस्ते पद्मालये रत्नायताक्षे पुष्पप्रिये विष्णुमनोनुकूले तत्पादमयीनितत्पाः श्रियैकादश श्रियाणिकाद श्रियं वसानाम् अमृत सत्यसंग श्रियदक्षं ददाति संयुक्तं सावर्कृतं संदत्तं सिद्धिदेव एवं वेदाः गों महादेवी च विद्महे विष्णुपत्नीं च धीमहि तन्नो लक्ष्मीं प्रचोदयात्। ओम महादेव्यै च विद्महे विष्णुपत्नीं च धीमहि तन्नो लक्ष्मीं प्रचोदयात्। तन्नुत्तराय विद्महे सरस्वती च धीमहि तन्नोदरा प्रचोदयात्। यै महालक्ष्मी सकलसौभाग्यमेधि तावयाय नमः। कावेरी उदी च प्राहारवात्म्यात्मननायज्ञाय மங்களாயை நமः அழைத்து வாழ்விப்பவர் கடாட்சமென்றும்